व्याख्या मुद्रां करसर सिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिक रुचिरे पुंडरीके निषण्णः अम्लान श्रीरमृत विशदैरंश विप्लावयन्माम् आविर्भूया दनग महिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणत क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति यामुपटले संबद्धा समेपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयः सज्जनाः एतस् संस्कृत शौर्यम् इति यामुपटल संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्य महाभाष्य व्याख्याने। मान्याः जानन्ते एव यत् साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य व्याख्यानं प्रचलति। तत्र अद्य तृतीयपादस्य प्रथमाध्यायस्य तृतीयपादस्य तत्रापि व्याख्यानं वर्तते। तत्र कण्वादिभ्यो यज्ञसूत्रविषये पूर्वदिने कश्चन विचारः तत्र प्रारम्भिकः सञ्जातः आसीत्। अद्य तस्मिन् एव विषये तत्र प्राधान्येन कथ्यते। कण्वादिभ्यो यक् इति सूत्रे भाष्यकारः तत्र जिज्ञासितवान् अत्र यक् इत्यत्र यः ककारः तस्य किं प्रयोजनम्। यद्यपि तस्य समाधानगुणवृत्तिप्रतिषेधार्थः अत्र ककारः अनुबन्धः वर्तते इत्युक्तवान्, किन्तु तस्य निराकरणमपि जातं यत् सार्धार्धात्कयोः अङ्गस्य गुणः कथ्यते। यश्च धातोः विहितः भवति प्रत्ययः सैव अर्धातुसंज्ञां लभते। अयं यक् यः प्रत्ययः वर्तते स धातुर्विहितः नास्ति, यतो हि कण्वादीनि प्रातिपदिकानि सन्ति। एवं रूपेण तस्य समाधानं तत्र दत्तमासीत्। एतस्मिन् विषये भाष्यकारः किमपि कथयेत् ततः पूर्वम् अत्र वचनं वर्तते वार्तिककारस्य कात्यायनस्य कण्वादिभ्यो वा वचनं, कण्वादिभ्यो वा वचनम् इत्यस्य किं तात्पर्यम् इति विषये विचारणीयं वर्तते। कण्वादिभ्यो वा इति वक्तव्यम्, अनन्तरं वार्तिकं भवति अवचने ही नित्यप्रत्ययत्वं चेत् वा वचनमिति नोच्यते। अक्रियवाणे हि वावचने नित्यः प्रत्ययविधि प्रसज्येत इति दोषः। किन्तु अनेन किमपि तात्पर्यं नायाति वावचनस्य, वावचनस्य किं प्रयोजनम्। एतस्मिन् विषये तत्र यद्यपि कैयटः किमपि अधिकं नो न वक्ति, सः केवलम् एतदेव कथयति। ककारप्रयोजनं दर्शयितुं वस्त्वन्तरम् उपलक्ष्यते कण्वादिभ्यो वा वचनं, यदा कण्वादीनि प्रातिपदिकानि तदा वा इति वक्तव्यम्। अर्थात् कण्वादीनि यानि द्विविधानि सन्ति अत्र प्रातिपदिकान्यपि वर्तन्ते तद्भिन्नाः, तत् अत्र प्रातिपदिकं तत्र वावचनं करणीयं प्रातिपदिकविषये, तत्र वैकल्पिकं तत्र प्रातिपदिकत्वम्। एकदा तत्र धातुत्वम् अपि सिद्ध्यति इत्यर्थः, एकदा तत्र पक्षे धातुत्वं पक्षे प्रातिपदिकत्वम् इति धिया अत्र वावचनं कर्तव्यम् इति वर्तते। केवलं धातुविषये वावचनम् इत्युच्यते तर्हि विकल्पेन अत्र यक् प्रत्ययः स्यात् तदा यथा कण्डूयते इति रूपं जायते तथैव अत्र अत्र किं भवति, तत्र कण्डु इत्यत्र अत्र तप्रत्यय लट्लकारे तप्रत्यये एत्वे कण्डूते अत्र शपि अवादेशे कण्डवते इति रूपं स्यात्। तत्र रूपद्वयस्य सिद्धिः भवति, कण्डूयते इत्यपि स्यात्
कंडवते इत्यभ्यतत्र उपविशति कंडवते इति उपविशति तन्न भवेत् इति कृत्वा बहुवचनं नाम तत्र वैकल्पिकम् अत्र एकवचनं नास्ति अपि तु वैकल्पिकम् अत्र धातुत्वं प्राप्तिगत्वञ्च इति धिया एतस्य विषये तत्र नागेशभट्टः भाष्यग्रन्थं व्याख्याति स कथयति तत्समाधेनैव ककार प्रयोजनमपि उक्तमेव भवति अत्र वस्त्वन्तरं यत् उपक्षिप्यते तस्य समाधानं करणीयम् प्रातिपदिकान्येव इत्यर्थः यदा प्रातिपदिकान्येव खण्ड्वादीनि तदा वा इति वक्तव्यम् अर्थात् केवल धातुपक्षे वा वचने क्रियमाणे खण्डवति इत्यनिष्टप्रयोग खण्डवति इत्यपि स्यात् खण्डवति इत्यपि स्यात् एतदेव तत्र एवं दत्तः वर्तते तत्र खण्ड्वादौ इत्यादौ उवगादि प्रसंगश्चेति भावः एवं तत्र उक्तवान् अर्थात् तत्र खण्डूवति इत्यपि स्यात् खण्डवति इत्यपि स्यात् यदा उवग् न भवति तदा शपि गुणि अवादेशे कृते सति खण्डवति इति उपनिष्टप्रयोगः प्रातिपदिकान् न प्रातिपदिकान्येव सन्तु अत्र सूत्रे करणे इत्यनुवर्तते करणे तेन खण्डूं करोति यत् अन्यथा तु अभावः खण्डूं करोति इति खण्डूयते अत्र करोतेः अनुवृत्तिर्भवति करणे अत्र सूत्रे करणे इत्यनुवर्तते करणे तेन खण्डूं करोति इत्यर्थे यक् अन्यथा तु अभावः तेन खण्डूत् खण्ड्वात् खण्ड्वौ इत्यादेः सिद्धिः यगन्तेभ्यस्तु न क्विप् अनविधानात् यगन्तेभ्यः तत्र क्विप् न भवति कथम् अनविधानात् तेन नोवङ् सहितः प्रयोगः तेन नौ उवङ् सहितः प्रयोग उवङ् सहितः प्रयोगो न भवति एवञ्च वा वचनं किमर्थम् इति वाच्यम् इति विषये सुख्यति इत्यादौ अतो लोपानापत्ते सुख्येत्यादौ सुखं तत्र लोपाभावार्थं लोपा लोपस्य अव तत्र लोपस्य लो इत्यादि लोपानापत्ते लोपापत्रेण स्यात् एतदर्थं वर्तते इत्थं नागेशः एतस्मिन् विषये समाहितवान् किन्तु सामान्येन तत्र अत एव बोध्यं यत्र यत्र वावचनमिति कथनेन प्रातिपदिकस्यापि तत्र ग्रहणं वर्तते अथ च धातूनामपि ग्रहणं वर्तते तर्हि धातुपक्षे एव यः भवति प्रातिपदिकपक्षे यः न भवति वावचनस्य कथनस्य आशयः न तु केवलं तत्र प्रातिपदिकपक्षे यः भवति न तु केवलं तत्र न तु प्रातिपदिकपक्षे अथ च धातुपक्षे उभयत्र यः वाचनम् इत्यत्र धातुपक्षे यः भवति धातुभिन्नपक्षात् प्रातिपदिकपक्षे यः न भवति इत्यर्थः इति वावचनस्य कथनस्य आशयः इति कैयडनागेशाभ्याम् अत्र विचारितं वर्तते अग्रे अत्र भवति तत्र को दोषः तत्र धातुविधित्वं प्राप्नोति अत्र धातुसंज्ञायां जातायां तदा क्युवादिप्रत्ययः इति भवन्ति तदा अत्र ह्रस्वस्य पीति कृते तुक् तीव्रेण तुक् विधि अत्र प्राप्नोति धातुविधित्वं प्रतिषेधः तत्र धातुविधे स्तुकश्च प्रतिषेधः धातुविधेः प्रतिषेधः तुकश्च प्रतिषेधः भवति अत्र धातुविधौ कुत्र खण्ड्वौ खण्ड्वः अचिष्णुधातुभिमायुरङ्गौ इत्यत्र उवगादेशः प्रसज्येत् यदा तत्र खण्डूयते इति खण्डूः इति भवति तदा अत्र स्त्रीत्वपेक्षायां यत्र ङीपिशति खण्ड्वी इति भवति खण्ड्वौ इति भवति खण्ड्वौ खण्ड्वः खण्डू इति भवति खण्डूयते इति खण्डूः खण्डू अत्र खण्डु इत्यस्मात् अत्र द्वित्वविवक्षां खण्डू औ इत्यत्र अशिष्णुधातुमङ्गानि धातुं मत्वा अतृङ्गादेशः प्रसज्येत धातुप्रच्छेदः धातुविधेस्तु अत्र अतः अत्र धातुविधे धातुसंज्ञायां जातायां अशिष्णुधातुमङ्गा युगो इति युवङ्गः प्रतिषेधः अत्र करणीयः इह खण्ड्वा खण्ड्व इत्यत्र नोङ् धातोः इति विभक्तेः उदात्तत्वप्रतिषेधः प्रसज्येत तुक्षप्रतिषेधः वल्गुमन्तु इत्यत्र अत्र ह्रस्वस्य तुक् इत्यनेन अत्र तुक् प्राप्नुयात् वल्गु इत्यत्र मन्तु इत्यत्र तस्य प्रतिषेधः यतो यत्र ह्रस्वः वर्तते अत्र क्युपि सति अत्र ह्रस्वस्य प्रति तुक् इति सूत्रेण अत्र तुकः अत्र स्थितिः स्यात् तस्य प्रतिषेधः वक्तव्यः
एवं अत्र एतस्मिन् विषये तत्र कैयटः किञ्चित् व्याख्याति, स कथयति क्रिया यथेष्टं रूपं न सिद्ध्यति इति दर्शयितुम् अत्र तत्र तत्र धातुविधिस्य प्रतिषेधः वक्तव्यः। कुत्र तुग् विधि भवति, कुत्र जा तत्र वङ् विधि भवति इति विषये यद्यपि प्रयोगः तत्र दत्तः वर्तते, किन्तु कथं सः प्रयोगः इति विषये उच्यते। कण्डूयशब्दात् विधीयते अकारलोपस्य स्थानिवत्वात् उभयङ्कर्तव्ये नास्ति। कण्डूयते इति शब्दात् अत्र यदा क्युत् प्रत्ययः भवति, अकारस्य लोपः भवति, अकारस्य लोपः भवति तदा तत्र कण्णै तत्र तत्र कण्डू इति जायते। यकारस्य कृते यकाराकारस्य लोपस्य कण्डू इत्यवशिष्यते, तदा उमङ्कर्तव्ये नास्ति, अर्थात् तत्र तस्य प्रसेदः भवति। एवं क्वि लुगुपधात्वचङ् परनिर्ह्रासकुत्वेष्विति निषेधः, तत्र निषेधः भवति। अथापि स्थानिवत्वात् उवङ् स्यात् तथापि वकारस्य ऊढ् करिष्यते। आदिष्टादचः पूर्वो वकारः इत्यूढीकर्तव्य स्थानिवत्वाभावः, अत एव ऊढः पुनरुवङ् न भवति। तत्र कण्डूशब्दात् औजसोः कृतयोः उमगः उवङ् प्राप्नोति, तत्र ओसुपि इति जडादेशः असंयोगपूर्वस्य उक्तः वर्तते, अत्र प्रवर्तते, अत्र यण् भवति। एवं रूपेण अत्र विचारः, यतो तत्र कण्डूशब्दात् औजसोः कृतयोः उवङ् प्राप्नोति ओसुपि इति जडादेशः असंयोगपूर्वस्य उक्तः, अतः तत्र तत्र यण् न भवति अनेन, यतो हि असंयोगपूर्वः अत्र संयोगपूर्वः वर्तते इति कृत्वा तत्र भवति कण्डु कण्डु इत्यत्र वर्तते। एवम् एवं भूतः विचारः अत्र समागतः। अत्र पुनः अग्रे दोषः दीयते, ह्रस्वयलोपोच, अत्र पूर्वं दोषद्वयं दत्तं, धातुविधेः प्रतिषेधः तुग्विधेः प्रतिषेधः इति, तत्र पूर्वं दोषद्वयं दत्तं वर्तते। अनन्तरं तत्र ह्रस्वयलोपोच इत्यपि दोषः दत्तः वर्तते। ह्रस्व विधिः यलोपविधि, ह्रस्वयलोपौ च वक्तव्यौ स्याताम्, स्याताम् अत्र ह्रस्व अत्र स्याताम् तत्र ह्रस्वयलोपौ च वक्तव्यौ स्याताम्। ह्रस्वः वल्गुः मन्तु, अत्र वल्गुधातुः वल्गूयते, तत्र वल्गूयते मन्तूयते, अत्र यदा क्युब् भवति तत्र वल्गु मन्तु अत्र भवति, अत्र ह्रस्वः करणीयः। किमर्थमिदं ह्रस् न ह्रस्वः एव अयम्, किमर्थमिदं न ह्रस्वः एव अयम्, अत्र अन्तरं गत्वा अकृतयकारे दीर्घत्वं प्राप्तम्, अकृतसार्वधातुकयुक्तसूत्रेण अत्र दीर्घः प्राप्नोति, तत्र ह्रस्वकरणाय आवश्यकः ह्रस्व इति कथनस्य आशयः। यद्यपि मन्तु वल्गु मन्तु इति धातु अत्र ह्रस्वः ह्रस्वान्तः एव वर्तते, ह्रस्वे ह्रस्वकरणस्य का आवश्यकता, ह्रस्वस्त्वस्तेव। तत्र यदा यकारः भवति अकृतसार्वधातुकयुक्तसूत्रेण दीर्घः भवति, तेन मन्तूयते वल्गूयते इति रूपं जायते, तत्र ह्रस्वसात् तदर्थम् अत्र विचारः वर्तते। अन्तरङ्गत्वात् अकृतयकारे इति दीर्घत्वं प्राप्नोति, तदर्थं ह्रस्व यलोपः, यलोपस्य वक्तव्यः कण्डूर्मन्तूर्वल्गुर्। अत्र यदा अत्र क्युवादिकार्यं भवति तदा तत्र पूर्व यदा अतो लोप इत्यत्र अकारस्य लोप अनन्तरं यकारस्य लोपः, यलोपस्य वक्तव्यः कण्डूर्मन्तूर्वल्गुः इत्यत्र। किमर्थ इदं नवलि इत्येव सिद्धम्, अत्र लोपो बर्वलि इत्येन सिद्धं स्यात्, तद् उच्यते न भवितुमर्हति लोपो बर्वलित्यस्य कार्यस्य लोपः, कथं वलि इत्युच्यते, वल प्रत्याहारे परे तत्र यकार अवकारस्य लोपो भवति, अत्र न चात्र वलं पश्यामः, अत्र वल प्रत्याहारस्य अत्र निमित्तत्वं नास्ति, न च क्युब्बरादि क्युब् प्रत्ययः क्युप् प्रत्ययः वकारः अवशिष्यते पूर्वं पेरप्रकृतस्य लोपात् प्राक् तत्र वकारः अवशिष्यते, ककारस्य तावत् शक्वते तेन इकारस्य हलन्तमित्यनेन पकारस्य इकारस्य उद्देश्यं नास्ति इत्यनेन पकारस्य हलन्तमित्यनेन वकारः अवशिष्यते प्रकृतसंज्ञा। वेरप्रकृतस्य इति प्रवृत्तेः प्राक् तत्र बलादित्वं वर्धते, तत्र बलादित्वस्य तत्र सत्तात् यकारस्य लोपः स्यात् इति कथनस्य आशा। अत एव उच्यते अथ ननु च क्युब् बलादिः, तदा उच्यते क्युब् बलादि कथं स्यात्,
तत्र बलादित्वने तत्र इडा तत्र लोभविवर्बलि इति सत्यस्य प्राप्तिः तत्रैव वकारस्य वैरप्रयुक्ते इत्यनेन वकारस्य लोपस्य प्राप्तिः भवति। अत्र लोपविधि बलवान् भवति इति कृत्वा पूर्वं लोपस्य स्थितिस्य क्यूपः तत्र क्यूपः लोपे कृते बलाद्यभावान् न प्राप्नोति अतः उच्यते। क्यूपः लोपे कृते यदा क्यूपः कारस्य लोपः अपि स्यात् तर्हि बलादित्वाभावात् अत्र कथं तत्र यकारस्य लोपस्य प्राप्तिः स्यात् तत्र प्रश्नः भवति यतो उभयोः प्राप्तिः तत्र लोपवर्वित्तिनेन यकारस्य लोपस्य प्राप्तिः वैरप्रयुक्तस्य इत्यनेन निमित्तस्य वकारस्य लोपस्य प्राप्तिः उभयोः लोपयोः प्राप्तयोः कस्य लोपः प्रथमं स्यात् इति तत्र प्रश्नः भवति। अतः भाष्यकारः कथयति इदं सम्प्रधार्यं क्यूपलोपः क्रियतां वलिलोपः एतदेव निश्चेतव्यं पूर्वं तत्र क्यूपलोपः भवति अथवा वलिलोपः भवति। प्रश्नः भवति किं कर्तव्यं परत्वात् क्यूपलोपः परत्वात् किं लोपः भवति यतो हि परत्वं वर्तते ककारस्य लोपः लष्पदिते इकारस्य द्विजो नास्ति ककारस्य हलन्त्यं वकारस्य वैरप्रयुक्तस्य किं लोपः भवति परत्वात् किं लोपः अपि च नित्यः खल्वपि किं लोपः किं लोपः नित्यः अपि वर्तते कृतेयलोपे प्राप्नोति अकृतेपि नित्यत्वात् परत्वात् च किं लोपे कृते बलाद्यभावात् न प्राप्नोति। अतः यदा क्यूपः सर्वापहार लोपः जायते तदा बलादित्वाभावात् अत्र यकारस्य लोपः सम्भवः नास्ति तर्हि कथं भवान् कथयति यकारस्य लोपः स्यात् भवतु नाम लोपः प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन तत् लुप्तं क्यूप् प्रत्ययम् आदाय तत्र बलिपरे तस्य लोपः स्यात् यकारस्य दोषः तदा उच्यते अत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति कर्तुं न शक्यते। अत्र वलिपरे लोपः इत्युच्यते यकारोकारस्य वल् इति किं तत्र वर्णः वल् नाम वल् वल् प्रत्याहारघटकवर्णाः तर्हि यत्र वलादिप्रत्यय इत्यते इत्यनेन वर्णानाम् आश्रित्य एतत् कार्यं प्रवर्तते अतः अत्र प्रत्ययलोपे प्रत्ययलक्षणं तस्य प्रवृत्तिः न भवितुमर्हेत् कथं तत्र वर्णाश्रये नास्ति प्रत्ययलक्षणम् इति परिभाषायाः तत्र सत्वा अतः अत्र प्रत्ययस्य अत्र प्रत्ययलोपकरणे प्रवृत्तिरेव न स्यात् फलाद्यलक्षणस्य कार्यस्य सत्त्वेन तस्य वर्णाश्रयत्वात् अग्रे उच्यते अथ क्रियमाणे पिबावचने यदा यगन्तात् किप् तदा एते दोषाः कस्मान् न भवन्ति अर्थात् वावचने क्रियमाणे यदा यगन्तात् किप् वर्तते तदापि एते दोषाः स्युः तर्हि तेषां दोषाणां वारणं भवान् कथं करिष्यति एते दोषाः स्युः तदानीमपि स्युः क्रियमाणे पिबावचने ते वावचनविषये एवं भूतानि समाधानानि यथा यानि भवतः अत्र प्रदत्तानि सन्ति तानि वावचने इत्यस्य क्रियमाणेऽपि स्युः तर्हि तेषां कथं समाधानं भवितुमर्हेत् इति प्रश्नः। अथ क्रियमाणेऽपि वाचने यदा यगन्तात् किं तदा एते दोषाः कस्मान्न भवन्ति तदा उच्यते नैतेभ्यः तदा किमुच्यते एतेभ्यः क्यु प्रत्ययः भवत्येव नै कथं न भवितुमर्हति यदा तस्य प्राप्तिरस्ति प्राप्तौ सत्यं तस्य वारकं किं स्यात् किं कारणम् उच्यते अन्येभ्योऽपि दृश्यते इत्युच्यते सूत्रं किमस्ति अन्येभ्योऽपि दृश्यते अन्येभ्यः प्रयोगेभ्यः अपि विहितः सः प्रत्ययः दृश्यते तदा कार्यं भवति यदा न दृश्यते तदा न भवति। किं तात्पर्यम् एतस्य एतस्य तात्पर्यम् एतदेव वर्तते यद् यगन्तेभ्यः कुत्रापि क्युप् न दृश्यते
यदा यगंतेभ्यः कुत्रापि क्युप न दृश्यते तदा तस्य वारण विषये कथम चिंतनं भवता क्रियते नैतेभ्यः क्युप दृश्यते तदा नैतेभ्यः इत्यस्य तात्पर्यं किम् तदा उच्यते तस्य कारणम् एवं वर्तते कर्तरिक्युपः विधानात् कण्डूः इति कथनेन तत्र कर्त्रर्थस्य तत्र सम्प्राप्तिर्न भवति कर्त्रर्थस्य तस्य अनवगमः अग्रे तत्र समाधानं वर्तते यथैव तर्हि क्रियमाणे पिवावचनन्योभिदृश्यते इत्यत्र किं न भवति अर्थात् यथा तत्र अक्रियमाणे पिवावचने यदा गन्तात् किं भवति तस्मिन् विषये यदा एते दोषाः दत्ताः सन्ति तथा यद् एतस्य समाधानं भवता कृतं यत् एतेभ्यः तदा एतेभ्यः किं नोत्पद्यते इति कथनं भवतः वर्तते किन्तु यदा वावचने इति क्रियते तदाप्यन्यो विदृश्यते इत्यत्र किं न भवति तस्मात् व्यवस्था यतोहि अक्रियमाणे वचनेन भविष्यति तत्र उच्यते अवश्यमेव एतेभ्यः क्युप एषितव्यः अर्थात् एतेभ्यः क्युप एषितव्यः स्वीकरणीयः कदम किं प्रयोजनम् एतानि रूपाणि यथा स्युः एतानि क्युप प्रत्ययान्तानि रूपाणि यथा भवेयुः तथार्थम् एतत्र अवश्यम् एतेभ्यः क्युप एषितव्यः तत्र प्रश्नः भवति तर्हि वावचनं कर्तव्यं वा न वा कर्तव्यं तत्र वाचनं कर्तव्यं न वा कर्तव्यम् उच्यते न कर्तव्यं कथं कर्तव्यम् उभयं कण्ड्वादीनि धातवश्च प्रातिपदिकानि सन्ति कण्ड्वादानि द्विविधानि सन्ति तानि कण्ड्वादीनि तत्र प्रातिपदिकान्यपि वर्तन्ते तत्र धातुरूपाण्यपि सन्ति कंडूयति इति क्रियां कुर्वाणे प्रयुज्यते कंडूयति ताम कंडून कंडूयन क्रियां कुर्वाणः तत्र तथा प्रयुज्यते अस्तिमे कंडूहु इति वेदना मात्रस्य सानिध्ये अस्तिमे कंडूहु इति तस्य वेदना मात्र तथा कंडू रूपाया पीडा भवति तस्य तत्र वेदना मात्रस्य सानिध्ये तथा उच्यते अतएव अत्र उच्यते भाष्यकार अपर आह धातु प्रकारणात् धातु कस्य च संजनादपि आह चायमिमं दीर्घं मन्ये धातुर्विभाषिता अत्र एषा कारिका भाष्यकारेण कथिता वर्तते धातु प्रकरणात् धातु प्रकरणे कण्ड्वादिभ्यो इत्यस्य कथनात् अत्र धातुः भवति अस्य तत्र कण्डादिगण पठिताः ये सन्ति तेषां धातुसंज्ञा भवति कस्य च असंजनादपि धातु प्रधान प्रतिबद्ध धातु तत्र धार धातु संज्ञा श्रण निषेधार्थ तत्र कार संजनादपि धातु कंडूयादि एते भवन्ति आह चाह मिमम दीर्घम तथा दीर्घांत पाठा च पक्षकम धातु येषां निश्चीयते आह चाह दीर्घम मन्ये धातुर विभाषिता तथा कंडवादिभ्यः धातु विभाषिता भवति कदाचित् सः तत्र धातु भवति कण्ड्वादि कदाचित् च प्रातिपदिकानि भवन्ति एव रूपेण इति विषये स्वयमेव तत्र तथा विधानस्य सत्त्वात् अत्र पृथक्तया वावचनकथनस्य आवश्यकता नास्ति इति सम्यक्तया प्रतिपादितवान् भाष्यकारः कण्ड्वादिभ्यो यकी सूत्रविषये अग्रे तत्र सूत्रं वर्तते कमेरणि एतस्य विषये वयं विचारयामः तत्रादौ कमेरणिङ् इति विषये काशिकाग्रन्थे कीदृशः विचारः वर्तते तावत् अस्माभिः द्रष्टव्यं काशिकाग्रन्थे तावत् तत्र विचारितमस्ति यत् कमेर्धातोरणिङ् प्रत्ययो भवति णकारः वृद्ध्यर्थः ङकारः आत्मपदार्थः कामयते कामयेते कामयते अत्र कं धातु अणिङ् भवति तत्र अनुबन्धद्वयम् एकः णकारानुबन्धः अपरः ङकारानुबन्धः
अत्र क्रमः भवति, प्रथमः क्रमः कस्य वर्धते उच्चारणे नकारस्य, नकारः किमर्थः रुद्ध्यर्थः। अत्र अचोणिति सूत्रेण यः अजन्तः यः धातुः तत्र रुद्ध्यर्थम् अत्र नकारः कृतः वर्तते। यश्च एवं धातुः सः तत्र अजन्तः धातुः सः नास्ति। तत्र किं प्रयोजनं स्यात्? तत्रापि यः अकारोपधकः, अकारोपधकस्य धातोः अत्र णित्वविधानाय अपि एतस्य स्वरूपं विद्यते। एवम् अत्र णकारः वृद्ध्यर्थः भवति, यः ङकारः अत्र णिङ् इति ङकारः वर्तते, धातुसंज्ञायां जाति यतो हि अत्र ङित् भवति। तत्र प्रदाते तत्र यः धातुः एवं वर्तते, अनुदात्ते अनुदात्ते यः धातुः ङित् यः धातुः, तस्मात् आत्मपदस्य नियमनं क्रियते। अत एव तत्र एवं भूतः एतस्य स्वरूपविशेषः वर्तते सूत्रस्य काशिकाग्रन्थे। भाष्ये तादृश तत्र एतस्मिन् सूत्रे कीदृशः विचारः आगतः? तत्रापि पूर्वम् अनुबन्धविषये विचारः अत्र वर्तितः, तत्र पूर्वमेव एतादृशी जिज्ञासा भीता वर्तते भाष्ये। किमर्थः णकारः, अत्र णकारानुबन्धः किमर्थो भीतः वर्तते, का आवश्यकता वर्तते णकारानुबन्धस्य, किमर्थः णकारः? उच्यते वृद्ध्यर्थः, इणिति इति वृद्धिर्यथा, अतः इणिति सूत्रेण वृद्ध्यर्थम् अत्र णकारानुबन्धः क्रियते। अत एव तत्र यः अकारोपधकः धातुः वर्तते तत्रापि अदुग्धाय इति वृद्ध्यर्थमपि तस्य आवश्यकता, वृद्ध्यर्थं सामान्यरूपं क्रियमाणेऽपि वैणकारे वृद्धिः न प्राप्नोति, किं कारणं किमिति च इति प्रतिषेधः। अर्थात् णकारे क्रियमाणेऽपि अत्र तु या तत्र वृद्धिर्भवति सा वृद्धिरत्र न प्राप्नोति, किं कारणं किञ्चित् चैति प्रतिषेधस्य तत्र सत्त्वात्, यतोहि अत्र किञ्चित् ङिति इति वर्तते, किञ्चित् सूत्रनिषेधस्य तत्र उच्यते। अत्र स्थितिद्वयम्, अत्र ङित्वमपि वर्तते णित्वमपि वर्तते, ङित्करणं प्रवाद्य अत्र णित्करणसामर्थ्यात् अत्र भविष्यति इति उक्तम्। अतः उत्तरमत्र पठति, णिङि णित् करणस्य सावकाशत्वात् वृद्धि प्रतिषेध प्रसंगः। णिङि णित् करणस्य सावकाशात्, णिति अत्र णिङ् धातु, णिङि प्रत्यये णित् करणस्य अवकाशः तत्र दत्तः वर्तते वृद्ध्यर्थम् अत्र। एवम् एतस्मिन् विषये अग्रे तत्र भाष्यकारः कथयति। अत उत्तरं पठति, णिङि णित् करणस्य सावकाशत्वात् वृद्धिप्रतिषेधप्रसङ्गः। भवान् कथयति णित् करणसामर्थ्यात् भविष्यति इति उच्यते, तर्हि किमर्थम् णित् ग्रहणं दत्तचरितार्थं वर्तते? तदा एतस्य विषये उच्यते णित्करणसामर्थ्यात् भविष्यति णित्करणसामर्थ्यात्, एतस्मिन् विषये उच्यते। तदा उत्तरं पठति, णिङि णित्करणस्य सावकाशत्वात् वृद्धिप्रतिषेधप्रसङ्गः। णिङि णित्करणं सावकाशं वर्तते, तस्य अवकाशः सञ्जातः, के अवकाशः वर्तते? का अवकाशः? सामान्यग्रहणार्थः णकारः, सामान्यतया ग्रहणार्थः त्रणकारः वर्तते इति तस्य उपयोगः वर्तते। अतः णिङि तत्र णित्करणं तत्र सावकाशं वर्तते, कथं कः अवकाशः वर्तते? सामान्यग्रहणार्थः त्रणकारः, सामान्यतः ग्रहणार्थं तस्य णकारस्य आवश्यकता वर्तते। क्व सामान्यग्रहणेन तत्र प्रयोजनं वर्तते णकारस्य? उच्यते णेरनिट्, अत्र णेरनिति कथनेन तत्र
किमपि सौकर्यं तस्य भवति। एवं सामान्य ग्रहणार्थानकारः अत्र वर्तते भोगोवकाशः सामान्य ग्रहणार्थः। अग्रे तत्र उच्यते सामान्य ग्रहणार्थः नकारः क्व सामान्य ग्रहणेन अर्थः अर्थेन नकारेण अर्थः। एवम् अग्रे तत्र विचार्यते यत्र गीतकरणमपि सावकाश अणिङित्यत्र गीतकरणो विषयः कः अवकाशः सामान्य ग्रहणा ग्रहणा ग्रहण विघातार्थम् अकारः सामान्य ग्रहणस्य अविघातार्थ सामान्य ग्रहणस्य अविघातस्य विघात न भवेत् तदर्थम् अत्र मकारः वर्तते क्व सामान्यं तत्र ग्रहणा विघात क्व अत्र सामान्य ग्रहणं सामान्य ग्रहण अविघातार्थेन प्रयोजनं वर्तते उच्यते तत्रैव वर्तते अर्थात् तत्र यत्र कार्यं क्रियते एव रूपेण तत्र सम्यक्तया विचारः सञ्जायते। एवम् अग्रे तत्र उच्यते कः अवकाशः सामान्यग्रहण अविघातार्थकारः को सामान्यग्रहण अविघातार्थेन अर्थः एतस्य किं प्रयोजनं वर्तते। एतस्मिन् विषये उच्यते यत् अग्रे उच्यते यत् अत्र को सामान्य ग्रहणाभिघातेर्थेन तत्र अत्रैव एतस्मिन् सूत्रे एव शक्यः अत्र सामान्य ग्रहणा ग्रहणौ अभिघातार्थः यत्नः अनुबन्धः आसंक्तुम् इति तत्र विचारयति गीतकरणवैयर्थविषये शक्यः अत्र सामान्य ग्रहण विघातार्थः अत्र सामान्य ग्रहण विघातार्थः शक्यः अन्यः अनुबन्धः असकृत् अत्र भवति। एवं तो सामान्य सामान्य अत्र सामान्यीकरण विघातार्थः अन्यः अनुबन्धः असंकृतः तत्र गकारानुबन्धतात् वृद्ध प्रतिषेधः प्राप्नोति गकारानुबन्धतात् वृद्ध प्रतिषेधः प्राप्नोति। तर्हि किं करणीयम् उच्यते अवश्यम् अत्र आत्मनेपदार्थः गकारोऽनुबन्धः आसंक्तव्यः एव अत्र अवश्यम् अत्र आत्मनेपदार्थाङ्गकारानुबन्धः करणीयः गकारानुबन्धः सत्येव आत्मनेपदत्वं स्यात् नीतः इत्यात्मनेपदं यथा स्यात् एवं रूपेण अग्रे विभक्ति एवम् उभयोः सावकाशयोः प्रतिषेधबलीयस्त्वात् प्रतिषेधः प्राप्नोति उभयोः अवकाशः वर्तते अर्थात् यः पूर्वं सूत्र यत् पूर्वं सूत्रं वर्तते तत्रापि सावकाशत्वम् एतस्य सूत्रापि सावकाश अग्रे तावत् उच्यते अवश्यमेव आत्मनेपदार्थं ककारबन्धः सन्ति इति जातं गीता आत्मनेपदं भवति अर्थात् अनुनादगीतात्मनेपदे सूत्रेण आत्मनेपदस्य तत्र नियमनं जायते एवम् एवम् उभयोः सावकाशयोः प्रतिषेधबलीयस्त्वात् प्रतिषेधः प्राप्तुषेधात् तत्र बलवत्तेपि अत्र भवति कार्यम् एवं रूपेण अत्र विचारः कश्चन एतस्य सूत्रस्य वर्तते अग्रेपि भूयान् विचारः तत्र उच्यते किमपि एवम् उभयोः सावकाशो प्रतिषेधबलीयस्त्वात् प्रतिषेधः प्राप्नोति इन्द्रियाचारप्रवृत्तिर् ज्ञापयति न कवेर्वृद्धिप्रतिषेधः भवति कवेः वृद्धिः प्रतिषेधः न भवति यदयं न कम्यमिच्छामि चमामिति मित्संज्ञया प्रतिषेधम् न एवम् अत्र किं भवति एवम् उभयोः सावकाशः प्रसिद्धवलीयस्त्वात् प्रतिषेधः प्राप्नोति कस्य प्रतिषेधः प्राप्नोति उच्यते अत्र एवं तर्हि आचार्यपुत्रज्ञा प्रति न कमेर्वृद्धिसन्देहो न कमेर्वृद्धिप्रतिषेधो भवति कमे वृद्धि प्रतिषेधो न भवति यदत्रयं कवेर वृद्ध यदं कमेर वृद्धि प्रतिषेधो वक्तव्यम् आचार्यपत्य तो ज्ञापयति यत् कम धातो अत्र वृद्धि प्रतिषेधे वृद्ध कवेर वृद्धेः प्रतिषेधः
करणीयः इति विषये चिन्तयति। यदयं न काम्यम् इच्छामि चमामिति मित्संख्याया प्रतिषेधम्। एवं अग्रे उच्यते यदयं न काम्यम् इच्छामि मित्संख्याया प्रतिषेधम् शास्ति अनेन ज्ञायते यत आचार प्रतिज्ञापति न कमेर बुद्धि को वा कर्तुं शक्यते। एवं रूपेण अत्र विचार संजातः। अग्रे तत्र एतस्मिन् विषये श्वः वयं तत्र चिन्तनं कर्ता स्मः। अधुना अध्याय विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं। जयतु भारतम्।